ॐ श्री परमात्मने नमः अथ पञ्चदशोऽध्यायः श्री भगवान् उवाच ऊर्ध्वमो नम दशाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अदोष्टोर्वं प्रसुतास्तश्च शाखा गुणप्रवक्ता विषयप्रवालाः अदश्च मूलन्दन सन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोऽपि लभ्यते नान्तो न चादेन च संप्रतिष्ठा अश्वत्थमेनं स्वरूढमूलमसङ्गशस्त्रेण दृढेन चित्ता ततःपदं तत्परिणागितव्यं यस्मिन् गता निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपत्ते यतः प्रवृत्ति प्रसिता पुराणि लीलमानमोहाजितसङ्गदोषा अध्यात्मनिन्दा विनिवृत्तकामाः वन्वेव मुक्ता सुखदुःखसौन्यर्गच्छन्ति मूढा परमव्ययं तत् न तत्पास्यते सूर्यो न शशङ्को न पावका यत्कृत्वा न निवर्तन्ते तद्धाम परमं मम त्वमेवोऽशो जीवलोके जीवभूतः सनातन मनःशिष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाभ्यक्रामतीश्वरा प्रेतानि संयाति वायोर्गन्धानि वाशय श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अदृष्टाय मनश्चाय विषयानपसेवते उत्क्रामन्तं स्थितं वापि गुञ्जानं वा गुणान्वितं विमूढानान् पश्यन्ति पश्यन्ति ज्ञानचक्षुषा इतन्तो योगिनश्चेन पश्यन्तस्थितं यतन्तो प्रकृतात्मानो नैनं पश्यं च चेतसा जगादित्यगतं तेजो यत्तत्तेजो विद्धिमामकं जगद्भासयते किल यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्धिमामकम् नामाविश्य च भूताने धारयाम्यहमोजसा पुष्णामि चोचिते सर्वा सोमो भूत्रामसात्मका अं विश्वारुणो भूत्वा प्राण्यां देहमाश्रिता प्राणापानसमायुक्ता चान्नेतं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्नामपोहनं च वेदेश्च सर्वे रामेव वेद्यो वेदान्तकृद्वेदविदेव चाहं कामिमो पुरुषो लोके चरश्चाक्षर एव च खिरस्सर्वाणि भूतानि कूटस्थोक्षरोच्यते उक्तमपुरुषस्त्वन्ये परमात्मे तु दारुता यो लोकत्रयमावेश्य विवर्तव्य ईश्वरा यस्माक्षरमतीतोः अक्षरादपि चोत्तमा अतोऽस्मि लोके वेदे च पतितः पुरुषोत्तमा यो मामे मम सम्मूढो जानाति पुरुषोत्तमं स सर्वविद्वदजिमां सर्वभावेन भारत इति गुहेशतमानुशास्त्र विमुक्तं वयानग एतद्भुत्वा बुद्धिमांसात् कृतकृतश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीता सोपमिच्छत् श्रीब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुराणपुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः।